नमः पूजयामि नमः। ओम आनवरूपिणे नमः द्रव्यां पूजयामि नमः। ओम जगदग्न स्वरूपाय नमः द्रव्यां पूजयामि नमः। ओम श्री राम राम प्रबुद्धाय नमः द्रव्यां पूजयामि नमः। ओम कृष्णाय नमः द्रव्यामि पूजयामि नमः। ओम कृत्याय नमः द्रव्यां पूजयामि नमः। ओम कलाय नमः द्रव्यां पूजयामि नमः। ओम कलिनाशिनी नमः द्रव्यां पूजयामि नमः। ओम बुद्धिरूपाय नमः द्रव्यां पूजयामि नमः। ओम बुद्धवार्याय नमः द्रव्यां पूजयामि नमः। ओम बुद्धवाखण्डिनी नमः द्रव्यां पूजयामि नमः। ओम कलिकीरूपाय नमः द्रव्यां पूजयामि नमः। ओम कल्याणाय नमः द्रव्यां पूजयामि नमः। कलिदुर्गतिनाश नमः द्रव्यां पूजयामि नमः। ओम कल्याणाय नमः द्रव्यां पूजयामि नमः। ओम श्री ह्रीं श्रीं क्लीं परमेश्वराय पूजयामि नमः। ओम कोटि सर्वधिकाय नमः द्रव्यां पूजयामि नमः। ओम कोटि गन्धर्व नमः द्रव्यां पूजयामि नमः। ओम केवलाय नमः द्रव्यां पूजयामि नमः। ओम करीनाय नमः द्रव्यां पूजयामि नमः। ओम काली नमः द्रव्यां पूजयामि नमः। ओम कलाकवल्लदायिनी नमः द्रव्यां पूजयामि नमः। ओम केशवी नमः द्रव्यां पूजयामि नमः। ओम केशवाय नमः द्रव्यां पूजयामि नमः। ओम केशवरे नमः द्रव्यां पूजयामि नमः। ओम केशव स्तुताय नमः द्रव्यां पूजयामि नमः। ओम रुद्ररूपाय नमः द्रव्यां पूजयामि नमः। ओम मूर्ति नमः द्रव्यां पूजयामि नमः। ओम रुद्राणी नमः द्रव्यामि पूजयामि नमः। ओम रुद्र देवता नमः द्रव्यां पूजयामि नमः। ओम नक्षत्र रूपाय नमः द्रव्यां पूजयामि नमः। ओम नक्षत्राय नमः द्रव्यां पूजयामि नमः। ओम नक्षत्रेण नमः द्रव्यां पूजयामि नमः। ओम नक्षत्रेश प्रिया नमः द्रव्यां पूजयामि नमः। ओम नित्या नमः द्रव्यां पूजयामि नमः। ओम नक्षत्रपतिवन्दिता नमः द्रव्यां पूजयामि नमः। ओम नागिनी नमः द्रव्यां पूजयामि नमः। ओम नागजन्नी नमः द्रव्यां पूजयामि नमः। ओम नागराज नमः द्रव्यां पूजयामि नमः। ओम नागेश्वरी नमः द्रव्यां पूजयामि नमः। ओम नाकन्या नमः द्रव्यां पूजयामि नमः। ओम नागिरी नमः द्रव्यां पूजयामि नमः। ओम नागात्मज नमः द्रव्यां पूजयामि नमः। ओम नागाद्यातन्या नमः द्रव्यां पूजयामि नमः।